तदनेकाभुव्यं नमः याशुश्रुतभासिमं बभूवते नमो शिवाय रव्याय तं तया नो रुद्रमृडया याते रुद्रशिवाय तनूरा घोरा पापकाशिनिः तया नस्तनुवा सन्तमया गिरिजन्ता विचाकगेहियामिषं गिरिजन्तहस्ते विशेषस्तवे शिवां गिरित्रतां कुरु मा हिंसीं पुरुषं जगद्दिवेन वचसत्त्वा गिरिसत्यावधामसि अद्य भोजा प्रथमो दैवो विषकहिञ्च सर्वं जम्भयन्तर्वाच्यया सुधान्यः असौ यस्तामृतुपभृस्तु मङ्गलः ये चेमां रुद्रा अभितो दिक्षुः श्रिता सहस्रशो वैषां हेण धीमहि असव्यो वनस्पतिनीलग्रीवो विलोहितः उतैनं गोपालो दृशन्नुदहार्यः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जय श्रीमन्महादेवाय नमः। नमो हिरण्यवाह।